सरस्वती नृत्यतु वाचि मे सदा सुप्रभातम् स्वागतम् शुभस्वागतम् सर्वेभ्यः छात्रेभ्यः। अद्य वयं पञ्चविंशतितमे दिनाङ्के शुक्रवासरे अष्टमकक्षायाः पाठं पठामः। अष्टमकक्षायाः रुचिरा पाठ्यपुस्तकं तृतीयो भागः वर्तते। अत्र पाठस्य नाम सदैव पुरतो निधेहि चरणम्। प्रपूर्वदिने अस्माभिः पाठस्य आरम्भः कृतः। पाठस्य आदर्शवाचनम् अनुवाचनं सम्पादितम्। पाठस्य अर्थः अवबोधितः। गतकक्षायां ह्यस्तने दिवसे अस्माभिः कवितायाः प्रतिपदस्य अर्थः ज्ञातः, शब्दार्थाः ज्ञाताः हिन्दीभाषायां, आङ्ग्लभाषायां, संस्कृतभाषायां च। व्याकरणांशाः, सन्धि इत्यादयः अपि अस्माभिः ज्ञाताः सन्ति। विशेष्य विशेषणम् अपि अस्माभिः अधीतम् अस्ति। मै डियर् स्टुडेण्ट्स्, इन् दिस् लेसन् इन् द प्रीवियस् क्लासस् वि हाव् डन् माडल् रीडिङ्ग्, फालो अप् रीडिङ्ग् अण्ड् एक्स्प्लेनेशन् आफ् दि पोयम्। At the same time, in the yesterday class, we have done the meanings of the words and visheshya visheshanas, adjectives we have discussed yesterday in detail. Today, we are going to deal with the exercises. Adhyayam patasya abhyasam pathamah. Tat purvam ekavaram कवितां पठामः, श्रद्धया शृण्वन्तु। चल चल पुरतो निधेहि चरणं, सदैव पुरतो निधेहि चरणं। चल चल पुरतो निधेहि चरणं, सदैव पुरतो निधेहि चरणं। गिरिशिखरे ननु निजनिकेतनं, विनैव यानं नगारोहणं। बलं स्वकीयं भवति साधनं, सदैव पुरतो निधेहि चरणं। पथि पाषाणा विषमाः प्रखराः, हिंस्राः पशवः परितो घोराः। सुदुष्करं खलु यद्यपि गमनं, सदैव पुरतो निधेहि चरणं। जहीहि भीतिं भज भज शक्तिं, विधेहि राष्ट्रे तथानुरक्तिं। कुरु कुरु सततं ध्येयस्मरणं, सदैव पुरतो निधेहि चरणम्। इति अनन्तरं शब्दार्थाः अस्माभिः ज्ञाताः सन्ति। अद्य अभ्यासस्य आरम्भं कुर्मः। प्रथमः अभ्यासः वर्तते, पाठे दत्तं गीतं सस्वरं गायतं। वयम् इतः पूर्वमेव गीतवन्तः। इदानीं द्वितीय अभ्यासं प्रति गच्छामः। प्रथम अभ्यासे भवन्तः किं कुर्वन्तु, इन् द एक्ससैजस् मै डियर् स्टुडेण्ट्स्, एस् इन् द फस्ट् एक्ससैज् please write down complete poem, please write complete poem. Second exercise, adho likitanam prashnanam uttarani ekapadena likhatam. So you have to answer these questions with one word only. So that's why you should be very careful. In the board exam same questions will come. You should be very thorough, where you have to answer with one word and which are the questions you have to answer with full sentence. Here it is asked only to answer in one word. Eka padena uttaram likhata. Prathamaha prashnaha, swakiyam sadhanam kim bhavati. Swakiyam sadhanam kim bhavati. What is your own instrument? What is your own instrument to achieve your goal? Jananti. Uttaram, balam. Balam swakiyam bhavati sadhanam. Iti kavitayam asti. Atra bhavadbhihi ekameva padam lekaniyam, balam iti. Dvitiha prashnaha, pathi ke vishamaha prakaraha. Pathi ke vishamaha prakaraha. भवन्तः उत्तरं जानन्ति,
पतिपाषाण विषमः प्रखरः इति कवितायाम् अस्ति। भवद्भिः एकमेव पदं लेखनीयं, तत् पदम् अस्ति पाषाणाः। किं पाषाणाः? तृतीयः प्रश्नः, सततं किं करणीयम्? सततं किं करणीयम्? What should you do always? As we say in the hostel, no? Please write your aim, stick on to your bed. So, please write in front page of your notebook, what is your goal in life. So, always you should focus on your goal. When you think that it is my goal, so your eagerness will be more to do the work. अत्र प्रश्नः अस्ति, सततं किं करणीयम्? उत्तरं, ध्येयस्मरणम्। उत्तरं, ध्येयस्मरणं, कुरु कुरु सततं ध्येयस्मरणम् इति अस्ति। चतुर्थः प्रश्नः, एतस्य गीतस्य रचयिता कः? एतस्य गीतस्य रचयिता कः? उत्तरं, श्रीधर भास्कर वर्णेकरः। श्रीधर भास्कर वर्णेकरः। अन्तिमः प्रश्नः, सः कीदृशः कविः मन्यते? What kind of poet he was? उत्तरं, राष्ट्रवादी। राष्ट्रवादी। अवगतं? पुनरेकवारं प्रश्नान् पठामि, उत्तरं च वदामि। ध्यानेन लिखन्तु, पश्यन्तु च। स्वकीयं साधनं किं भवति? उत्तरं, बलम्। पथि के विषमाः प्रखराः? उत्तरं, पाषाणाः। तृतीयः प्रश्नः, सततं किं करणीयम्? उत्तरं, ध्येयस्मरणम्। चतुर्थः प्रश्नः, एतस्य गीतस्य रचयिता कः? उत्तरं, श्रीधर भास्कर वर्णेकरः। अन्तिमः प्रश्नः, सः कीदृशः कविः मन्यते? उत्तरं, राष्ट्रवादी कविः मन्यते। अनन्तराभ्यासं पठामः। तृतीयः अभ्यासः अत्र अस्ति, मञ्जूषातः क्रियापदानि चित्वा रिक्तस्थानानि पूरयत। मञ्जूषातः क्रियापदानि चित्वा रिक्तस्थानानि पूरयत। प्रथमम् अहं पदानि पठामि, तेषाम् अर्थञ्च वदामि, तदनन्तरं वाक्यपूर्तिः सरला भविष्यति। निधेहि स्थापय किप्? विधेहि स्थापय किप्? जहीहि त्यजतु अथवा मारय इत्यर्थः भवति। देहि नाम ददासि, प्लीज गिव्। भज, रिमेम्बर्, भज, आल्वेस् स्मरतु इत्यर्थः। चल, मो, अग्रे चल इति। कुरु, करोतु इत्यर्थः भवति। दु, पुनः निधेहि, विधेहि, जहीहि, देहि, भज, चल, कुरु। यथा, अत्र उदाहरणं दत्तम् अस्ति, त्वं पुरतः चरणं निधेहि। अत्र मुख्यतया भवद्भिः मनसि अवस्थापनीयं यत् एतानि सर्वाणि अपि क्रियापदानि मध्यमपुरुष एकवचने सन्ति। पश्यामः, त्वं विद्यालयम्? उत्तरं, चल। राष्ट्रे अनुरक्तिं विधेहि, विशेषरूपेण स्थापनीयं विधेहि। मह्यं जलं देहि। भवती भिक्षां देहि इति भवन्तः श्रुतवन्तः खलु?
देहि गिव मी मह्यम जलम देहि गिव मी वाटर। मूढ़ डैश धनागम तृष्णाम। दिस लाइन इज वेरी फेमस लाइन फ्रम श्री शंकराचार्य's मोहमुद्गर स्तोत्रम। सम आल्सो कॉल इट एज ए भजगोविंद स्तोत्रम। आई विल जस्ट टेल यू जस्ट फॉर द बेनिफिट जस्ट फॉर नॉलेज सेक आई एम रिपीटिंग यू। भज गोविंदम भज गोविंदम गोविंदम भज मूढ़मते संप्राप्ते सन्निहिते काले नहीं नहीं रक्षति डुक्रिंकरणि। भज गोविंदम भज गोविंदम गोविंदम भज मूढ़मते संप्राप्ते सन्निहिते काले नहीं नहीं रक्षति डुक्रिंकरणि। मूढ़ जहि धनागम तृष्णा कुरु सद्बुद्धिं मनसि वितृष्णा यल्लभसे निज कर्मोपात्तं वित्तं तेन विनोदय चित्तं। मूढ़ जहि धनागम तृष्णा। अंडरस्टूड? सो मूढ़ जहि धनागम तृष्णां जहि। सो दैट मीन्स इट इज अ वेरी फिलोसॉफिकल। That is the Bhajagovinda Stotra. Please Google it and get the script and read with the meaning. It you will be benefited very high. And you may not be understanding. It is very philosophical. Please, and it is going to enhance your knowledge. Please Google it and read once. Again, same Bhajagovindam. Bhajagovindam. सततम् ध्येयस्मरणम् कुरु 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 सततम् ध्येयस्मरणम्। सम सेंटेंसेस आर टेकन फ्रॉम द पोयम, सम अदर सेंटेंसेस आर टेकन फ्रॉम भजगोविंदम एंड सम आर द जनरल सेंटेंसेस। अत्र दत्तेषु वाक्येषु कानिचन वाक्यानि कवितायाः स्वीकृतानि सन्ति। कानिचन वाक्यानि मोहमुद्गर स्तोत्रम अथवा भजगोविंद स्तोत्रात् स्वीकृतानि सन्ति। अन्यानि सामान्यानि वाक्यानि सन्ति। पुनरेकवारं अहम् उत्तरैः सह पठामि सोत्तरं पठामि। यथा त्वं विद्यालयं चल राष्ट्रे अनुरक्तिं विधेहि मह्यं जलं देहि मूढ़ जहीहि धनागम तृष्णाम् भज गोविंदम् सततम् ध्येयस्मरणम् कुरु सततम् ध्येयस्मरणम् कुरु। एवं तृतीयः अभ्यासः समाप्तः। चतुर्थः अभ्यासः अस्ति आ उचितकथनानां समक्षम् आम् अनुचितकथनानां समक्षम् न इति लिखता। इफ द स्टेटमेंट्स आर राइट प्लीज राइट आम, इफ दे आर रॉन्ग प्लीज राइट न। यथा उदाहरणं दत्तं पुरतः चरणं निधेहि ऑलवेज कीप वन स्टेप अहेड। यस आम। अनंतरं निज निकेतनं गिरिशिखरे अस्ति Your real house is on the peaks of the mountain. Aam. Uttaram asti. Aam. Swakiyam balam badhakam bhavati. Your own strength will be obstacle for you. Is it? No. Your own strength is always instrumental to achieve your aim. साधकम बाधकम। सी द वर्ड्स, ओनली वन लेटर ही हैज चेंज्ड। साधकम, सो साधकम मीन्स इट विल हेल्प यू। बाधकम, इट विल डिस्टर्ब यू। सो दैट्स व्हाई वी शुड बी वेरी केयरफुल व्हेन वी आर यूजिंग द वर्ड। साधकम हेल्पफुल, बाधकम ऑब्स्टेकल। योर ओन स्ट्रेंथ विल नेवर
बी ऑब्स्टेकल फॉर यू। एतत् किमस्ति? न, न इति लेखनीयं, नो। पथि हिंस्राः पशवः न सन्ति। ऑन द वे क्रूयल एनिमल्स आर नॉट देयर। Who doesn't have challenges in the life? Everybody has challenges. Cruel animals. Animals, you know, manushya rupena mrugascharanti. So animals in the forms of human, they are roaming around you. So who will disturb you? The people around you unknowingly will disturb you. So these are all the challenges in life. So you have to come over. That's why pati himsraha pashavaha na santi iti ashuddham. Tasmat na. Answer is na. Gamanam sukaram asti. Moving to your aim is very easy. Is it so? No. Gamanam sukaram easy. Dushkaram difficult. सुदुष्करं खलु यद्यपि गमनम्, वेरी वेरी डिफिकल्ट। सो यू शुड नो दैट दीज आर ऑल द एंटोनिम्स। सुकरम इत्यस्य विलोम पदम दुष्करम्, गमनम दुष्करम अस्ति। यथा बाधकम इत्यस्य विलोम पदम साधकम इति अस्ति। सुकरम इत्यस्य विलोम पदम दुष्करम्। गमनम सुकरम अस्ति न, भवद्भिः किं लेखनीयं? न इति लेखनीयम्। सदैव अग्रे एव चलनीयम्, ऑलवेज गो अहेड। यस, आम, सदैव अग्रे एव चलनीयम्। सो शैल आई रीड वंस अगेन? जस्ट प्लीज नोट डाउन एंड राइट प्रॉपरली। निज निकेतनम गिरिशिखरे अस्ति, आम। स्वकीयं बलम बाधकं भवति, न। पथि हिंस्राः पशवः न सन्ति, न। गमनं सुकरम् अस्ति, न। सदैव अग्रे एव चलनीयम्, आम्। फर्स्ट एंड लास्ट वन वर द आम्, रिमेनिंग थ्री आर न। अनन्तराभ्यासं पठामः। वाक्यरचनया अर्थभेदं स्पष्टीकुरुता। सो ऑल ऑफ यू रिटन एंट्रेंस एग्जाम, now the pattern is changed. Earlier we used to have writing in the language, in the other languages, English and regional language. This exercise used to come, which sounds like same, similar, but the, in the meaning they are very different. Paritaha purataha. Paritaha means sarvataha, surrounding you. Purataha means in front of you, and you should be very careful to make the sentences with that. Whenever you make the sentence, you form the sentence using the word paritaha, tadanim dvitiya vibhaktyah prayogah karaniyah. You have to use only dvitiya vibhakti. Just like I'll tell you one example. Vidyalayam paritaha उद्यानानि सन्ति, सराउंडिंग द स्कूल देर आर गार्डन्स। अस्माकं विद्यालयं परितः, विद्यालयं परितः उद्यानानि सन्ति। भोजनालयं परितः सदनानि सन्ति, सराउंडेड द मेस हाउसेस आर देयर। अवगतं? परितः। कंदुकं परितः क्रीडकाः भवन्ति, सो प्लेयर्स आर सराउंडेड द बॉल, अराउंड द बॉल प्लेयर्स विल बी देयर। गुडं परितः पिपीलिकाः भवन्ति, गुडं परितः, सो गुड जागरी, अराउंड द जागरी एंट्स विल बी देयर। एवं अध्यापकं परितः, अध्यापकं परितः छात्राः भवन्ति। मातरं परितः पुत्राः भवन्ति, अंडरस्टूड? अराउंड।
पुरतः, when you use पुरतः in front, so कथम use विद्यालयस्य पुरतः विमानम अस्ति, in front of the school there is an aeroplane, पुरतः अध्यापकस्य पुरतः छात्राः उपविशन्ति, अवगतम्? एवं शिवस्य पुरतः नंदी भवति, शिवस्य पुरतः नंदी भवति, अवगतम्? मम गृहस्य पुरतः क्रीडांगणम् अस्ति, इन फ्रंट ऑफ माय हाउस देयर इज ए प्लेग्राउंड, पुरतः. सो एवमेव वयम् अग्रिम कक्षायां एतेषां पदानां अर्थं वाक्यरचनायाः अभ्यासं च करिष्यामः. सो प्लीज डोंट रिपीट माय ओन सेंटेंसेस व्हिच आई हैव गिवन यू. सो दीज आर ऑल हेल्पिंग सेंटेंसेस टू मेक योर ओन सेंटेंसेस. प्लीज आई विल अप्रिशिएट यू इफ यू राइट योर ओन सेंटेंसेस. धन्यवादाः. भवतु शुभदिनं, भवतु अनुदिनं. गृहे तिष्ठन्तु, स्वस्थाः जीवन्तु. धन्यवादः.